द्वितीयस्कन्धः अथ सप्तमोऽध्यायः 7th chapter from श्लोका 11 तत्रे ममास भगवानः क्षीरसादः साक्षात् स यज्ञपुरुषः तपनीयवर्णः छन्दोमयो मखमयोऽखिल देवतात्मा वाचो बभूवुरुषतीश्वसतोऽस्य नष्टः मत्स्यो युगान्तसमये मनुनोपलब्धः शोणीमयो निखिल जीवनिकायकेतः विस्त्रंसितानुरुभये सलिले मुखान्मे आदाय तत्र विजहारः वेदमार्गान् क्षीरोदधौ अमरदानवयूतपानाम् उन्मत्तताम् अमृतलब्धय आदिदेवः पृष्ठेन कच्छपवपुर्विदधार गोत्रम् निद्राक्षणः अद्रिपरिवर्तकशानकण्डूः त्रैविष्टपोरुभयः स नृसिंहरूपम् कृत्वा भ्रमद्भ्रुकुटिदंष्ट्रकरालवक्त्रम् दैत्येन्द्रमाशु गदयाभिपतन्तमारादूरौ निपात्य विददार नखैः स्फुरन्तम्
ಅಂತಃಸರಸ್ಯುರುಬಲೇನ ಪದೇ ಗೃಹೀತಃ ಗ್ರಾಹೇಣ ಯೂತಪತಿರಂಬುಜಹಸ್ತ ಆರ್ತಃ आहेदमादिपुरुषाखिल लोकनाथ तीर्थश्रवः श्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरणार्तिनमप्रमेयः चक्रायुधः पतकराजभुजाधिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्मात् हस्ते प्रगृह्य भगवान् कृपयोञ्जहार जयान् गुणैरवज अवरजोऽप्यदिते सुतानाम् लोकान् विचक्रमहिमान्यदथादि यज्ञः मां वामनेन जगृहे त्रिपदच्छलेन याज्ञामृते पतिचरन् प्रबुभल्न चाल्यः नार्तो बलेन यमुरुक्रमपादशौचम् आपशिखाधृतवतो विबुधाधिपत्यम् यो वै प्रतिश्रुतमृतेन चिकीर्षदन्यत्
आत्मानमङ्गशिरसा हरये भीमेने तुभ्यं च नारद वृषं भगवान् विवृद्धभावेन साधु परितुष्ट उवाच योगम् ज्ञानं च भागवतम् आत्मसतत्वदीपम् यद्वासुदेव शरणाविदुरञ्जसैव चक्रं च दिक्ष्वविहतं दश सुस्पतेजः मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसुदमं व्यदधात् स्वकीर्ति सत्ये त्रिपृष्ठ उशतीं प्रतयन् चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजा मृज आशु हन्ति यज्ञे च भागममृतायुरवावरुन्ध आयुश्च वेदमनुशास्यवतीर्य लोके क्षत्रं क्षयाय विधिनोपभृतं महात्मा ब्रह्मद्रुबुज्झितपतं नरकार्तिलिप्सु उद्यन्त्यसौ अवनिकण्टकमुग्रवीरः
त्रिसप्त कृत्वा उरुधार परश्वधेन अस्मत्प्रसाद सुमुख कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरोर्निदेशे तिष्ठन्वनं सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्च्छत् यस्मादात् उदधिरूढभयाङ्गवेपः मार्गं सपद्य रिपुरं हरवद्दिदक्षोः दूरे सुहृन्मतितरोस शुशोण दृष्ट्या तातप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्णमहेन्द्रवाहदन्तैर्विलम्बितककुञ्जुष ऊढहासम् सद्योऽसुभिः सह विनेष्यति दारहर्तुः विस्फूर्जितैर्धनुष उच्चरितोऽधिसैन्ये भूमे सुरेतरवरूत विमर्दितायाः क्लेशव्ययाय कलया सुतकृष्णकेशः जात
ततः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि च आत्ममहिमोपनिबन्धनानि लोकेन जीवहरणं यदुलौकिकायाः त्रैमासिकस्य च पदाशकटोपवृत्तः यद्रिङ्गतान्तरगतेन दिवि स्पृशोर्वा उन्मूलनं द्विरथकार्जुनयोर्न भाव्यम् यद्वै व्रजे व्रजपशून् विशतो यपीठान् कालान् स्वजीवयदनुग्रह दृष्टिवृष्ट्या तच्छुद्धयेति विषवीर्य विलोल जिह्वम् उच्चाटयिष्यदुरगं विहरन् हृदिन्याम् तत्कर्म दिव्यमिव यन्निशि निश्चयानम् दावाग्निना शुचिवने परिदह्यमाने उन्नेष्यति व्रजमतो वसितान्तकालम् नेत्रे पिदाय सबलो नदिगम्य वीर्यः गृह्णीत यद्यदुपबन्धममुष्यमाता शुल्बं सुतस्य न तु तत्तदमुष्यमाति शुल्बं
यज्जृम्भतोऽस्य वदने भुवनानि गोपी संवीक्ष्य शङ्कितमनः प्रतिबोधितासीत् श्रीहरये नमः।